पश्यन्तु अत्र अनेके वृक्षाः सन्ति, अत्र अनेक लताः अपि सन्ति। एतेषां वृक्षादीनां नामानि के जानन्ति? न महोदय, वयं सर्वेषां नामानि न जानीमः। अहो, एषः वटवृक्षः, अहं तु जानामि। शोभन, एषः कः वृक्षः, जानाति किम्? आम्, अहं जानामि, एषः तु अश्वत्थः। समीचीनम्, अस्तु। एतेषाम् औषधीनां नामानि के जानन्ति? अहं जानामि, सः कर्णिकारः, सः बकुलः। महोदय, एषः अर्जुनः किम्? सत्यम्, एषः अर्जुनः एव। श्रीमन्, एषा ब्राह्मीलता वा? एषा ब्राह्मीलता, एषा बुद्धिप्रदा भवति। आचार्य, एषा का? एषा खर्जूरहरिद्रा। राधे, किं भवती जानाति? एषा का लता? न महोदय, अहं न जानामि। अहं जानामि, एषा लता आत्मगुप्ता। महोदय, एतत् किं फलम्? एतत् हरितकम्। महोदय, कियत् उदुम्बरफलम्? सत्यं, तत् उदुम्बरफलम् एव। महोदय, एषा कुमारी वा? सत्यम्, एषा कुमारी एव। एषा केशवर्धनार्थम् उत्तमा भवति। महोदय, एतेषां नामानि वदन्तु। सः अटरुषः, एषा पिप्पली, एतत् उशीरम्, एतत् पिपासाशमनं करोति। अस्तु, इदानीं भवन्तः एव औषधीनां परिचयं यच्छन्तु। सः कदम्बः, एषः प्लक्षः, एतत् मधुकम्। एषा समङ्गा, एषा कुमारी। सा जपा, एषा दुर्वा। एतत् आमलकम्, एतत् विपीतकम्। वटवृक्षस्य अपरं नाम भवन्तः जानन्ति किम्? न जानीमः, कृपया वदन्तु। एतस्य अपरं नाम नेग्रोधः। एषः एव अस्माकं राष्ट्रियवृक्षः। छात्राः, अहं चिन्तयामि एषा तु पिप्पली। न महोदय, एतत् तु चन्दनम्। एवं वा, साधु साधु, एतत् चन्दनम् एव। सर्वे सम्यक् ज्ञातवन्तः। अस्तु, समयः अतीतः, गच्छामः, श्वः पुनः मिलामः। आम् महोदय, अद्य चलामः। धन्यवादः। वयम् अस्माकं संवादे सः, सा, तत्, एषः, एषा, एतत् इति बिन्दून् पठितवन्तः। धन्यवादः।